ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णं सर्वसिद्धाय दडाडं मनोवाञ्छित सिद्धिदायकं भवतु।
ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु।
ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमु सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु। ॐ ह्रीं ह्रं णमो सर्वसिद्धाय दडाळं मनोवाञ्छित सिद्धिदायकं भवतु।